येनाक्षरसमाम्नायमधिगम्य महेश्वरात् कृत्स्नं व्याकरणं प्रोक्तं तस्मै पाणिनये नमः। येन धौता गिरः पुंसां विमलैः शब्दवारिभिः तमश्चाज्ञानजं भिन्नं तस्मै पाणिनये नमः। वाक्यकारं वररुचिं भाष्यकारं पतञ्जलिं पाणिनिं सूत्रकारं च प्रणतोऽस्मि मुनित्रयम्। योगेन चित्तस्य पतेन वाचां मलं शरीरस्य च वैद्यकेन योपाकरोत्तं प्रवरं मुनीनां पतञ्जलिं प्राञ्जलिरानतोऽस्मि। वृत्तौ भाष्ये तथा धातुनामपारायणादिषु विप्रकीर्णस्य तन्त्रस्य क्रियते सारसङ्ग्रहः। इत्युपसङ्ख्यानपति शुद्धगणा विवृतगूढसूत्रार्थ व्युत्पन्नरूपसिद्धिः वृत्तिर्यङ्काशिका नाम। व्याकरणस्य शरीरं परिनिष्ठितशास्त्रकृत्यमेतावत् शिष्टः परिकरबन्धः क्रियतेऽस्य ग्रन्थकारेण। इदानीम् ऊकालोज्झ्रस्वदीर्घप्लुतः इति संज्ञासूत्रं प्रणयति सूत्रकारः। एतावत्पर्यन्तम् आतिदेशकसूत्रं सूत्रस्य प्रकरणमेकं परिसमाप्य लाङ्कुटादिभ्यो यणङ्यत् इति आरभ्य आतिदेशकसूत्रमस्ति। कित्वद्भवति कित्वत् न भवति कित्वत् विकल्पेन भवति इति कित्वस्य अतिदेशः बहुरूपेण विहितः। इदानीं संज्ञासूत्रं प्रणयति ऊकालोज्झ्रस्वदीर्घप्लुतः इति। अत्र ऊ इति कुक्कुटरवः तत्र स्वीकृतः। तत्र कुक्कुटः यथा उ ऊ ऊ इति आदौ प्रभाते ध्वनिं करोति, रौति, एवं तत्र उकारः ह्रस्वः दीर्घः प्लुतः इति कृत्वा तत्र त्रिविधः अपि लोके दृष्टः इति कृत्वा तत्र तस्य वर्णस्य ऊकारस्य ग्रहणं कृतवान् सूत्रकारः। ऊकालः अच् ह्रस्वदीर्घप्लुतः। ऊकालः इत्युक्ते तत्र तावत् आदौ ऊकालः इत्युक्ते तत्र प्लुतस्य श्रवणमस्ति, प्लुतस्य दर्शनमस्ति। ऊकालः इति कृत्वा प्लुतस्य ह्रस्वदीर्घप्लुतसंज्ञाः भवन्ति इति शङ्का स्यात्, परं तथा नास्ति। यतोहि वयं सर्वे जानीमः एकमात्राकालिकः ह्रस्वो भवति, द्विमात्राकालिकः दीर्घः भवति, त्रिमात्राकालिकः वर्णः प्लुतसंज्ञको भवति इति। एवं कृत्वा तत्र वयं मातृकापाठे अपि तथा वर्तते। पश्यामः कथमस्ति। ऊकालः प्रथमाविभक्तिः एकवचनम्, अच् प्रथमाविभक्तिः एकवचनं, ह्रस्वदीर्घप्लुतः प्रथमाविभक्तिः एकवचनम्। अत्र न्यासकारः किमपि आक्षेपति। ऊकालः यस्य अचः सः ऊकालः इति। ऊः कालः यस्य अचः स ऊकालः इत्युक्ते बहुव्रीहिसमासं करोति। अस्य कः अर्थः अथवा अर्थः विपरीतः अत्र ऊः कालः यस्य अचः इति। अयन् ऊः इति वर्णः, कालः इति क्रिया, एवं वा? कालः कः पदार्थः? क्रियारूपः खलु। यदि क्रिया इति नास्ति तर्हि अयं कालः इति वक्तुं शक्यते वा? यदि क्रिया नास्ति चेत् तर्हि तत्र कालः अपि नास्ति। कालः नाम क्रिया पश्यामः। ननु च अयक्तोऽयं निर्देशः। तथा हि ऊ इति शब्दः, कालस्तु क्रिया। तत् कुतः अत्र सामानाधिकरण्यं? शब्दस्य क्रियया सह अथवा क्रियायाः शब्देन सह सामानाधिकरण्यं कथम् इत्युक्ते ऊः कालः यस्य अचः इति बहुव्रीहिसमासे अनयोर्मध्ये सामानाधिकरण्यं स्यात् खलु। समानाधिकरणबहुव्रीहिसमासे ऊ इति शब्दस्य काल इति शब्देन सह सामानाधिकरण्यं स्यात्। सामानाधिकरणं नाम किं नाम? सामानाधिकरण्यं समान अधिकरणं, समानम् अधिकरणं।
स्थानम् अधिष्ठानम् इति। स्तमनस्थानं। हा इत्युक्ते द्वावपि समानौ स्याताम् तदा अनयोर्मध्ये विशेषविशेषणभावः सम्भवति। इदानीं सामानाधिकरण्यम् अपेक्षितम् ऊ इति शब्देन काल इति शब्देन। कालस्तु क्रियावाचकः कालः। ऊ इति शब्दः अनयोर्मध्ये सामानाधिकरणं न भवति इति आक्षेपति। तस्य समाधानं वक्ति नैष दोषः। यस्मात् ऊ इत्यत्र अयम् ऊ इति शब्दः विवक्षितः नास्ति। किं तर्हि इति चेत् इत्येतत् सहिचरितायाम् उच्चारणक्रियायाम् इह साहचर्यात् ऊ इत्येष शब्दः वर्तते इति वदति। ऊ इति शब्दः विवक्षितः न, अपि तु ऊ इति शब्दस्य उच्चारणार्थं यः कालः अपेक्षितः अथवा उच्चारणक्रिया, ऊ इति शब्दः न, अपि तु तत्सहचरितायाम् उच्चारणक्रियायाम् इयं क्रिया ऊ इत्युक्ते ऊ इत्यस्य ऊ इति वर्णस्य उच्चारणा या क्रिया वर्तते तं बोधयितुम् ऊ इति शब्दः अत्र विवक्षितः, अपि तु न तु साक्षात् ऊ इति शब्दः। अवगतं वा? ऊ इति शब्दस्य उच्चारणार्था या क्रिया सा अत्र ऊ इति शब्देन विवक्षितः साहचर्यात्। ऊ इत्येतत् सहचरितायाम् उच्चारणक्रियायाम् इह साहचर्यात् ऊ इत्येष शब्दः वर्तते। एतेन ऊ इति शब्दः कस्य अर्थस्य बोधकः? इदानीं क्रिया इत्यस्य ऊ इति क्रियायाः बोधकः। उच्चारणक्रिया। उच्चारणक्रियायाम् ऊ इति शब्दः वर्तते। अतः ऊ इति कः इति चेत् ऊ इति कालः अथवा क्रिया। इयमपि क्रिया कालः, सापि कालः अपि क्रियारूपः। अतः इदानीं सामानाधिकरण्यं सम्भवति इति नैषदोषः। यस्मात् ऊ इत्येतत् सहिचरितायाम् उच्चारणक्रियायाम् इह साहचर्यात् ऊ इत्येषः शब्दः वर्तते। एवमपि अयुक्तम् इति वदति। कः? न्यासकारः आक्षेपति। एवमपि अयुक्तं, यतः ऊ इत्येतत् सहिचरितं यदुच्चारणं तद् ऊकारस्यैव न अन्यस्य अचः। तत् कथं सोऽयम् अन्यसम्बन्धिन्या क्रियया ऊकालः स्यात्? नहि यज्ञदत्तसम्बन्धिनेभिः चित्रकविभिः देवदत्तः चित्रगुरुर्भवति। इदानीम् ऊ इत्यस्य उच्चारणार्था या क्रिया वर्तते सा कस्य? ऊकारस्य। ऊ इस वर्ण के उच्चारण करने का जो क्रिया है, उच्चारण के सहचरित जो क्रिया है, वो किसका साथ है? उसको ऊ उसके साथ ही होगा। ऊ के उच्चारण जो है वो ऊ का ऊ संबंधित होगा, अन्य संबंधित तो नहीं होगा, है ना? तो इदानीम् अयम् ऊ इत्यत्र कः अर्थः अपेक्षितः अथवा विवक्षितः इति चेत् तत्सहिचरित उच्चारणक्रिया। ऊ कालः, कालः अपि क्रिया। तो अनयोर्मध्ये सामानाधिकरणमस्ति इति वदति, परन्तु इदानीं द्वितीयः आक्षेपः कस्य उपरि इति चेत् अन्यपदार्थः अचः इति कथम्? अन्यपदार्थः ऊ कालः यस्य अचः इति अन्यपदार्थे अज्निवेशः कथम्? यतोहि ऊ कालः ऊ इत्यस्य उच्चारणं यदस्ति तत् ऊ सम्बन्धी वर्तते, अन्यसम्बन्धी कथं स्यात्? अतः ऊ इत्येतत् सहिचरितं यदुच्चारणम् ऊ सहिचरितम् उच्चारणं यदस्ति तत् ऊकारस्य एव भवति, अन्यस्य अचः न सम्भवति। तत् कथं सः अन्यसम्बन्धिन्या क्रियया ऊकालः स्यात्? अज्वर्णस्य उच्चारणं कस्य नाम अज्वर्णस्य उच्चारणं यदस्ति तत् अचः भवति, ऊ इत्यस्य उच्चारणं तु ऊकारस्य भवति। एवं नहि यज्ञदत्तसम्बन्धिनेभिः चित्रकविभिः देवदत्तः चित्रगुरुर्भवति। चित्राः गावः यज्ञदत्तस्य,
अतः यज्ञदत्तः चित्रगुरुर्भवति। भवतु वा? कथं देवदत्तः चित्रगुरुः स्यात्? चित्राः गावः यज्ञदत्तस्य, अतः यज्ञदत्तः चित्रगुरुर्भवति। देवदत्तः अपि चित्रगुरस्ति इति कथं वक्तुं शक्यते? न शक्यते खलु। यदि चित्राः गावः यस्य अस्ति सः चित्रगुरुर्भवति, यः नास्ति सः चित्रगुरुर्न भवति। चित्राः गावः यज्ञदत्तसम्बन्धिनी, अतः यज्ञदत्तः चित्रगुरुः भवितुमर्हति, देवदत्तः चित्रगुरुः भवितुं नार्हति। एवं सति ऊ इति कालः ऊकारस्य भवति, अचः न सम्भवति। अतः एवमपि अदोषः। अत्र समाधानं पुनः वदति, अयमपि अदोषः वत्यर्थस्य यः विवक्षितत्वात्। वति तद्वत् ऊकालवत् कालः यस्य, तस्य च विनापि वतिना गम्यमानत्वात्। परपदार्थेषु हि प्रयुज्यमानाः शब्दाः वतिम् अन्तरेणापि वत्यर्थं गमयन्ति इति उक्तमेतत्। तदेतदुक्तं भवति। ऊ इति एतत् सहचरितजा उच्चारणक्रियया तुल्य उच्चारणक्रिया कालाख्या यस्य अचः स ऊकालः इति। परिष्कारं करोति। ऊकाल ऊहु कालः तुल्यकालः यस्य अचः इति। वाङ्काल इव कालो यस्य इति दीक्षितैः एवमेव व्याख्यानं कृतम्। वाङ्काल इव कालो यस्य, वाङ्काल नाम ऊकाराणां ह्रस्वदीर्घप्लुतानां, वाङ्काल इव कालः, तत्र वत्यर्थः तत्र विवक्षितः वर्तते। ऊ इति एतत् सहचरितया उच्चारणक्रियया तुल्य उच्चारणक्रिया कालाख्या यस्य अचः स ऊकालः इति। अवगतं वा? ऊकाल इति शब्दनिर्देशः एव असाधुः वर्तते इति आक्षेपः कृतः, तस्य समाधानमपि उक्तम्। अवगतं वा? ऊकाल का जो काल है वो तो ऊकाल का है, उकार का है, अन्य चौंके नहीं हो सकते हैं। तो ये आक्षेप था दूसरा। तो उन्होंने कहा कि नहीं, यहाँ पर वती अर्थ भी है। ऊकाल के समान जो काल है, उच्चारण काल है, हाँ, उनको भी हम ऊकाल इस शब्द से ग्रहण करते हैं। तो एवं च ऊकालः इति निर्देशः कथम् इति एतत् परिहृतम्। ऊकालः इत्युक्ते अत्र बहुव्रीहि समासः, तत्र मध्यमपदलोपः वर्तते। वाङ्काल इव कालः इति मध्यमपदस्य लोपः अस्ति। ऊकालः यस्य अचः इति एवं बहुव्रीहि समासः। उश्च ऊश्च ऊश्च इति ऊः इति प्रश्लेषेण निर्दिश्यते। उकारः दीर्घः कृतः एकमात्राकालिकः, उकारः द्विमात्राकालिकः, ऊकारः त्रिमात्राकालिकः ऊकारः, एतेषां प्रश्लेषः इति ऊः। वाङ्काल इव कालः यस्य सः ऊकालः, बहुव्रीहि। का वृत्तिः अत्र? शब्द का मतलब क्या हुआ? वाम वाम षष्ठी बहुवचनम, ऊकार का षष्ठी बहुवचनम। ऊकारों के काल के समान काल है, उच्चारण काल है जिनके। षष्ठी बहुवचन तो गुरु का गुरु नाम होता है ना? हाँ, तो ऊकार वाम कैसे हुआ? एक निमिषम्। ऊ इति अस्ति अत्र, अयं प्रश्लेषः। गुरुशब्दः ह्रस्वान्तः, अयं तु दीर्घान्त प्लुतः, नाम इत्यादिकं न भवति। ऊ आम वाम। ओके। अत्र नुमागमः यदस्ति, नुमागमो वा? ह्रस्वनद्यापो नुट् न भवति अत्र। कुतः? ह्रस्वान्तं नास्ति अत्र, प्लुतान्तः। अतः ह्रस्वनद्यापो नुट् न भवति। ऊ प्लस् आम वाम षणादेशः।
वाम्। अस्तु, हम्म। का वृत्तिः? ऊ इति त्रयाणाम् अयं मात्रिक द्विमात्रिक त्रिमात्रिकाणां प्रश्लिष्टनिर्देशः। तत्र ऊ इत्यत्र केवलः त्रिमात्राकालिकः ऊकारः अस्ति इति न मन्तव्यम्। अत्र तु एतेषां मात्रिक द्विमात्रिक त्रिमात्रिकाणां प्रश्लिष्टनिर्देशः वर्तते। तेषां ह्रस्व दीर्घ प्लुत इति द्वन्द्व एकवद्भावे पुल्लिङ्गनिर्देशः। इदानीं वृत्तिं वदति, अथवा क्षम्यतां, ह्रस्वदीर्घप्लुतः इति द्वन्द्व एकवद्भावे पुल्लिङ्गनिर्देशः। इदं किमर्थं वदति? हा, अत्र ह्रस्वदीर्घप्लुतः इति निर्देशः अपि असाधुः इति आक्षेपः। ऊ इत्यत्र के अभिप्रेताः वर्णाः इति चेत् मात्रिक द्विमात्रिक त्रिमात्रिकाः इति संव्याख्याय इदानीं ह्रस्वदीर्घप्लुतः इति अयं निर्देशः असाधुः वर्तते। कुतः? ह्रस्वदीर्घप्लुतम् इति स्यात् अथवा ह्रस्वदीर्घप्लुताः इति स्यात्। यदि समाहारद्वन्द्वसमासः क्रियते, द्वन्द्वसमासः अयं, तत्र समाहारद्वन्द्वसमासे कृते किं स्यात्? नपुंसकलिङ्गता स्यात्। पाणिपादम्, एवम् एवं वा? स नपुंसकम् इति सूत्रम्। यत्र एकवद्भावः द्वन्द्वस्य भवति तत्र नपुंसकलिङ्गनिर्देशः स्यात्। न अत्र तु परवल्लिङ्गम् इति परवल्लिङ्गता क्रियते, इतरेतरयोगद्वन्द्वः आश्रयते इति चेत् तर्हि तत्र बहुवचनं स्यात्। ह्रस्वदीर्घप्लुताः इति वा स्यात् अथवा ह्रस्वदीर्घप्लुतम् इति वा स्यात्। ह्रस्वदीर्घप्लुतः इति निर्देशः असाधुः। अवगतं वा? आं महोदय। तस्य विवरणं दास्यते अत्र। अत्र सूत्रकारस्य विलक्षणमिदम् अयं प्रयोगः, विलक्षणप्रयोगः। ह्रस्वदीर्घप्लुतः इति द्वन्द्व एकवद्भावं, द्वन्द्वसमासः एकवद्भावः च विधीयते, पुल्लिङ्गनिर्देशश्च क्रियते। सूत्रकारस्य अयं प्रयोगः, अन्यत्र न करणीयमेवं। ह्रस्वदीर्घप्लुताः इति वा वक्तव्यं, ह्रस्वदीर्घप्लुतम् इति वा वक्तव्यं। ह्रस्वदीर्घप्लुतः इति सूत्रकारस्य अयं प्रयोगः, तत्रैव अयं साधुः। ऊ इति एकः संज्ञी, ह्रस्वादयश्च संज्ञाः तिस्रः इति संख्यातानदेशो न स्यात् इति मन्यमानं प्रति आह। एवं किमर्थं मात्रिक द्विमात्रिक त्रिमात्रिकाणां प्रश्ननिर्देशः इति किमर्थं वदति वृत्तिकारः इति चेत् एतदर्थम्। ऊ इति एकः संज्ञी, ह्रस्वादयः संज्ञाः इति संख्यातानुदेशः। एकमात्रिकस्य ह्रस्वः, द्विमात्रिकस्य दीर्घः, त्रिमात्रिकस्य प्लुतः इत्येवं संख्यातानुदेशो न स्यात्, केवलस्य प्लुतस्यैव तिस्रः संज्ञाः स्युः इति यः मन्यते तं प्रति अत्र सर्वमस्ति मात्रिक विमात्रिक त्रिमात्रिकाणां प्रश्लिष्टनिर्देशः। एवमेव समाहारद्वन्द्वः सनपुंसकम् इति एकत्वं क्लीबत्वं च लभते। अत्र कथं पुल्लिङ्गनिर्देशः इति चेत् पुल्लिङ्गनिर्देशः अत्र ब्राकेट्स् मध्ये सौत्रः इति वक्तव्यं। ह्रस्वदीर्घप्लुतः इति द्वन्द्वैकवद्भावे पुल्लिङ्गनिर्देशः सौत्रः इति वक्तव्यं, सूत्रकारकृतः। एतेन ऊकालः अत्र यः आक्षेपः, नाम अत्र आक्षेपः कः आसीत्? वतिनिर्देशः अस्ति, बहुव्रीहिसमासः न सङ्गच्छते इति प्रश्नः आसीत्, स वारितः। अत्र प्रश्लेषः अस्ति वा इति चेत् आम् अस्ति। अन्यत्र ह्रस्वदीर्घप्लुतः इति एकवद्भावः कथम् अथवा पुल्लिङ्गनिर्देशः कथम् इति चेत् तद्विषये अपि समाधानम् उक्तम्। एतेन सूत्रं सम्यगस्ति इति, सूत्रे कश्चन दोषः नास्ति इति उक्तम्। इदानीं सूत्रार्थं पश्यामः। ऊ ऊ ऊ इत्येवं कालः अच् यथाक्रमं ह्रस्वदीर्घप्लुत इत्येवं संज्ञो भवति। यथाक्रमं संख्यातानुदेशः अस्ति इति सूचयति। यथाक्रमं ह्रस्वदीर्घप्लुत इति एवं संज्ञो भवति। के उकारः ऊकारः ऊकारश्च इत्येवं कालः अच्, उकारेण तुल्यः कालः यस्य अचः वर्तते। एतेषां त्रयाणां तुल्यकालः येषाम् अचां वर्तते ते ह्रस्वदीर्घप्लुताः इत्येवं संज्ञकाः भवन्ति।
उदाहरणं प्रदर्शयति। उकालः सः ह्रस्वसंज्ञको भवति, अतः दधि मधु। अत्र इकारः अकारः उकारः ते सर्वे ह्रस्वसंज्ञकाः। ऊकालः दीर्घः, कुमारी गौरी। अत्र आकारः ईकारः औकारः ईकारः इति एते दीर्घसंज्ञकाः। ऊकालः प्लुतः। देवदत्ता अत्रन्वसि। अत्र वाक्यस्य टेः प्लुतो उदात्तः इति प्रकरणे एकं सूत्रमस्ति। तत्र सूत्रं किम्? अनन्तस्यापि प्रश्नाख्यानयोः इति। देवदत्ता त्वम् अत्र भवसि, अत्र नु असि। अत्र एवं यदा प्रश्नः भवति तत्र अनन्ते विद्यमानस्यापि शब्दस्य प्लुतो भवति इति उच्यते। अतः अत्र अन्ते नास्ति देवदत्ता। यं प्रति प्रश्नः वर्तते स शब्दः अन्ते नास्ति, आदौ वर्तते। अनन्तस्यापि प्रश्ने आख्याने प्रश्नविषये प्लुतः जायते। देवदत्ता अत्रन्वसि। अवगतं वा? यस, वो पहले जो आक्षेप था ना, ह्रस्व दीर्घ प्लुतम होना चाहिए, नहीं तो प्लुताः होना चाहिए। हाँ, तो उसका आंसर क्या था? सूत्र है, वो सूत्रकार का ये विषय है ना। सूत्रकार ने उसका अच्छा। उस नियम का अनुसरण नहीं किया है, अथवा पुल्लिंग निर्देश जो है ये गलत है, उसको तो नपुंसकलिंग में होना चाहिए था। एक वचन आप सही मानते हैं तो नहीं, ये एक वचन सही है तो आर्ष प्रयोग जैसा। आर्ष प्रयोग वही सौत्र निर्देश। सौत्र निर्देश से ये साधु है। अस्तु, इदानीं प्रथमः दोषः ऊकालोज्झ्रस्वदीर्घप्लुतः। अस्य सूत्रार्थं पुनः पठामि। ऊ ऊ ऊ इत्येवं कालः अच्। उकारस्य उच्चारणकालेन सह समानः उच्चारणकालः यस्य अचः वर्तते सः ह्रस्वसंज्ञकः। एवं द्विमात्राकालिकेन ऊकारेण सह उच्चारणकालः यस्य अचः वर्तते सः अच् दीर्घसंज्ञकः एवं प्लुतसंज्ञकः। एवं कृत्वा तत्र सूत्रार्थः वर्णितः। इदानीम् आक्षेपः वर्तते, दोषः। कः दोषः इति चेत् एकस्य अनेकसंज्ञाकरणं न सङ्गच्छते इति हेतोः ऊ इत्यत्र प्रश्लेषः इति ज्ञायते। एवं वा? ऊकालोज्झ्रस्वदीर्घप्लुतः। इदानीं न्यासकारं वयं नाम व्याख्यानं न पठितवन्तः वयं, साक्षात् सूत्रम् आदौ तस्य दर्शनं कृतवन्तः। ऊकालोज्झ्रस्वदीर्घप्लुतः इति सूत्रस्य श्रवणमात्रेण कः आक्षेपः वर्तते इति चेत् ऊकालः इति वर्तते। तत्र कालशब्दस्य किं स्थानं? कालः इति किमर्थम् अपेक्षणीयम्? ऊ अच् ह्रस्वदीर्घप्लुतः इति वदतु। किमर्थं कालशब्दस्य ग्रहणं कृतम् इति? अरे, ऊ अच् ह्रस्वदीर्घप्लुतः इति चेत् ऊ इति एकः एव अस्ति, प्लुतः ऊकारः, तस्यैव ह्रस्वदीर्घप्लुतः इति अनेकाः संज्ञाः भवेयुः। तर्हि दोषः इति चेत् तथा नास्ति। यतोहि एकस्य संज्ञिनः अनेकाः संज्ञाः इति तु अयुक्तम्। एवं वा? एकः संज्ञी अनेकाः संज्ञाः, युक्तं वा इदम्? अयुक्तं खलु? अयुक्तम्। अतः अनेकसंज्ञाकरणेन किं ज्ञायते? अत्र प्रश्लेषः अस्ति इति ज्ञायते। एवं वा?
ऊ इत्यत्र प्लुतनिर्देशः यः सूत्रे कृतः तत्र प्रश्लेषः अस्ति। ह्रस्वः दीर्घः प्लुतः इति तेषां त्रयाणां तत्र प्रश्लेषः अस्ति इति ज्ञायते। ज्ञायते वा? एकस्य अनेकसंज्ञाकरणं न सङ्गच्छते इति हेतोः ऊ इत्यत्र प्रश्लेषः अस्ति इति ज्ञायते सामान्यं। नेक्स्ट् तत्र तेन उः ऊः ऊः इति संज्ञिनः ह्रस्वः दीर्घः प्लुतः इति संज्ञाः। अत्र उकारः संज्ञात्रयम् ऊकारः संज्ञात्रयम् ऊकारः संज्ञात्रयम् इति एवं कृत्वा एकैकस्य संज्ञात्रयं तु न भवति। कुतः? यथा संख्यमनुदेशः समानाम्। एवं वा? संज्ञिनः त्रयः संज्ञाः तिस्रः ह्रस्वः दीर्घः प्लुतः इति संख्यातानुदेशो भवति। एवं वा? केवलस्य ऊकारस्य संज्ञा भवति तर्हि उकारः ह्रस्वः ऊकारः दीर्घः ऊकारः प्लुतः इति एवं भवति। अरे तथा नास्ति। ऊकारस्य ह्रस्वदीर्घप्लुतसंज्ञाकरणं न। अत्र अच् इति पदमेकं वर्तते। ऊ अच् ह्रस्वदीर्घप्लुतः इति। ऊ अच् अनयोर्मध्ये विशेषविशेषणभावः कल्पनीयः। एवं वा? श्रूयते वा? हरि ओम्। इदानीं प्रश्लेष इत्युक्ते प्रश्लेषः इत्युक्ते श्लेषः कृतः प्रकर्षेण श्लेषः सम्यक् मिश्रितः इत्यर्थः। तत्र कालशब्दस्य अपेक्षा नास्ति इति आक्षेपति। अत्र कालशब्दस्य अपेक्षा नास्ति। ऊ इत्यस्य ह्रस्वसंज्ञा ऊ इति दीर्घसंज्ञा ऊ इति प्लुतसंज्ञा सर्वेषाम् अचः सिद्ध्यति। नाम उकारस्य ह्रस्वः ऊकारस्य दीर्घः त्रिमात्राकालिकस्य प्लुतः इति उकारविषयकः इदं सूत्रं न। उकारविषयकम् इदं सूत्रं न, अपि तु सर्वेषाम् अचाम् एवं क्रमः सिद्ध्यति। यतोहि अत्र अच् इति वर्तते खलु। ऊ कालः अच् इति अस्ति। कालशब्दं विनापि कालशब्दं तत्र सर्वं सिद्ध्यति। कथम्? ऊ ऊ ऊ इति अच् ऊ ऊ ऊ इति अच् इति अनयोः विशेषविशेषणभावः कल्पनीयः। पुस्तकमस्ति वा? कृपया लिखन्तु। ऊः उकारः प्लुतः ऊः कॉमा अच् कॉमा ह्रस्वदीर्घप्लुतः इति। लिखितं वा? इदानीम् ऊः अच् अनयोर्मध्ये विशेषविशेषणभावः कल्पनीयः। कीदृशः भवति विशेषविशेषणभावः? तत्र कालकृतं सादृश्यं स्थानकृतम् असादृश्यम्। अयम् अच् कीदृशः इति चेत् ऊ इति विशिष्टः। ऊ विशिष्टः अच्। ऊ विशिष्टः अच् इत्युक्ते कालकृतं सादृश्यं स्थानकृतम्। अच् इति केषां संज्ञा? अकारादारभ्य ऐकारपर्यन्तं पठितानां वर्णानां संज्ञा अच् इति। एवं वा? औकारपर्यन्तम्। अच् इति संज्ञा अकारादारभ्य औकारपर्यन्तं पठितानां वर्णानाम् अस्ति। एतेषाम् अच् इत्यस्य ऊ इत्यनेन सह विशेषविशेषणभावः कथं सिद्ध्यति इति चेत् एवं सिद्ध्यति।
अत्र विशेषणं किम् आश्रित्य भवति? कालकृतं सादृश्यम् आश्रित्य भवति। अकारे यः कालः, अकारोच्चारणकालः उकारोच्चारणकालः समानः। परन्तु समानमस्ति इत्येव न, तत्र भेदमपि स्यात्। किं कृतं भेदं? स्थानकृतं भेदम्। अकारः कंठस्थानिकः, उकारः ओष्ठस्थानिकः। स्थानकृतं भेदं कालकृतं सादृश्यं च आश्रित्य ऊ इत्यस्य विशेषणभावः कर्तुं शक्यते अच्चित्यनेन सह। कर्तुं शक्यते वा? आम् आम्। एवं सति अच् ऊ अनयोर्मध्ये विशेषविशेषणभावेन एव कालः समानः इति कालः आक्षिप्तः, विशेषविशेषणभावः कालमाश्रित्य कृतः। इत्युक्ते विनापि कालशब्दम् अत्र कालः अभिप्रेतो वर्तते। एवं वा? इत्युक्ते तत्र कालशब्दः अपेक्षितः वा इदानीं? मास्तु, नापेक्षते। अतः ऊः अच् ह्रस्वदीर्घप्लुतः इति एतावत् भवतु। किमर्थम् ऊ कालः इति उच्यते इति आक्षेपः। अवगतं वा? अवगतम्। अयम् ऊ इति ह्रस्वः, ऊ दीर्घः, ऊ प्लुतः, एतत् सर्वम् अथवा एते अचां ह्रस्वदीर्घप्लुतः इति संज्ञाः यथासङ्ख्यमनुदेशः समानाम् इति नियमादेव सिद्ध्यति। अयं नियमः तु सर्वदा अपेक्षणीयः एव। एवं स्थिते ऊ इति अच् इति अनयोर्मध्ये विशेषविशेषणभावेन कालकृतं सादृश्यं स्थानकृतं च असादृश्यम् आश्रित्य विशेषविशेषणभावः कल्पितुं शक्यते। एतेन विनापि कालशब्दं तत्र कालस्य अवगतिः अत्र वर्तते, कालस्य अभिप्रायः वर्तते। तो ऊकालः एकमात्रिकस्येव अचः, ह्रस्वसंज्ञा द्विमात्रिकस्य दीर्घसंज्ञा त्रिमात्रिकस्य प्लुतसंज्ञा इति अचां सिद्ध्यति। किमर्थं कालग्रहणं क्रियते इति प्रथमः आक्षेपः। अवगतं वा? अस्तु, इदानीं द्वितीयः दोषः। कीदृशः अयम्? इदानीम् ऊ इति अयं ह्रस्वः यः अस्ति सः अण् वर्णः अस्ति, एवं वा? उकारः अण् संज्ञकः अस्ति। अण् इत्युक्ते स्वसवर्णानां ग्राहको भवति, स्वसवर्णानां ग्राहको भवति, अतः अण् संज्ञायाः इदं प्रयोजनम्। अणुदित् सवर्णस्य चाप् प्रत्ययः इति। सवर्णाः के? एते सर्वे सवर्णाः। एवं वा? 18 भेदाः उकारस्य। ह्रस्वः उदात्तः, ह्रस्वः अनुदात्तः, ह्रस्वः स्वरितः, ह्रस्वः सानुनासिकः उदात्तः, अनुनासिकः उदात्तः, सानुनासिकः अनुदात्तः, सानुनासिकः स्वरितः। एवं कृत्वा तत्र दीर्घस्य प्लुतस्य च इति। एवं निरनुनासिकाः 9, सानुनासिकाः 9। एवं वा? ऊ इति 18 भेदाः। कथं गृह्यते एवम्? अणुदित्सवर्णस्य च प्रत्ययः इति नियमात् गृह्यते। इदानीं सूत्रं किमस्ति? ऊकालः ह्रस्वदीर्घप्लुतः इति क्रियते। इदानीं कालस्य उपरि आक्षेपः कृतः, कालः मास्तु इति उच्यते। भवतु नाम कालः इति शब्दः अस्ति इति मन्यामहे। इदानीं कथं कृत्वा अत्र ऊ इति अयम् उकारः सः अण् संज्ञकः अस्ति, एवं वा? अण् संज्ञकः अस्ति इति कारणेन सः सर्वान् गृह्णाति, ह्रस्वं दीर्घं प्लुतं च गृह्णाति, एवं वा?
ऊ इति शब्देन ह्रस्व उकारेण अथवा एकमात्राकालिक उकारेण ह्रस्वसंज्ञकाः ये उकारस्य भेदाः ते दीर्घाः प्लुताः एते सर्वे गृह्यन्ते। इदानीं ह्रस्वसंज्ञा भवति तद्वत् उकारेण सह एकमात्राकालिक उकारेण ये दीर्घाः प्लुताः ये अण्त्वात् परिगृहीताः तेषामपि ह्रस्वसंज्ञा स्यात्। अवगतं वा? अवगतं वा? प्रश्नः अवगतो वा? पुनः वदामि। इदानीम् ऊ एकमात्राकालिकः, रैट्? द्वितीयः ऊ द्विमात्राकालिकः, ऊ त्रिमात्राकालिकः। अनयो एतेषां मध्ये यः एकमात्राकालिकः ऊ इति अस्ति स अण्संज्ञकः अपि अस्ति, एवं वा? यः एकमात्राकालिकः उकारः सः अण्संज्ञकोऽपि अस्ति। अयम् अण्संज्ञकः किं करोति? अण्सवर्णान् गृह्णाति इति वदति। अण्सवर्णान् गृह्णाति इत्यस्य कः अभिप्रायः? अयं ह्रस्वः उकारः दीर्घं प्लुतं च गृह्णाति। इदानीम् ऊ इत्यस्य विधीयमाना संज्ञा ह्रस्वः इति संज्ञा सा अण्त्वात् आक्षिप्तानां दीर्घानां प्लुतानां च सा ह्रस्वसंज्ञा भवति, एवं वा? दीर्घस्य दीर्घसंज्ञा भवति, प्लुतस्य प्लुतसंज्ञा भवति, परन्तु दीर्घप्लुतयोः कुत्र? अण्त्वात् आक्षिप्तयोः तयोरपि ह्रस्वसंज्ञा स्यात्। कुतः? अण्सवर्णान् गृह्णाति। अवगतं वा? पुनः हिंदी भाषया वदामि। ऊ जो एकमात्राकालिक है, ऊ जो द्विमात्राकालिक और ऊ त्रिमात्राकालिक, ऐसे तीन ऊकार है हमारे पास। उसमें जो एकमात्राकालिक अकार है, उकार है, वो अण् भी है। अब जो एकमात्राकालिक का जो उकार है उसको जो हम ह्रस्व संज्ञा दे रहे हैं, वो ह्रस्व संज्ञा केवल एकमात्राकालिक उकार के साथ ही नहीं जुड़ेगा, अपितु वो उकार अण् होने के कारण उस अण्त्वाद जो आक्षिप्त ह्रस्व और दीर्घ दो हैं उनको भी ह्रस्व संज्ञा होने लगेगी। अवगतम वा? क्योंकि ऊ का मतलब केवल ऊ नहीं है। ऊ क्योंकि अण् है, वो अण् अपने अष्टादश भेद के साथ आएगा। अब जो संज्ञा है ह्रस्वः, ये केवल 3 भेदों के लिए नहीं है या तो 6 भेदों के लिए नहीं है, अभी तो इनके पूरे सभी भेदों के लिए ह्रस्व संज्ञा होने लगेगी, क्योंकि ये सारे ही ऊ है। उन सभी को ह्रस्व संज्ञा होने लगेगी, अर्थात ये जो दीर्घ है इनको दीर्घ संज्ञा भी होगी और के साथ साथ ह्रस्व संज्ञा भी होगी। ये जो प्लुत है ये तीनों प्लुत संज्ञा भी होंगे, ये 6, और इनके साथ साथ इनके ह्रस्व संज्ञा भी होगी। सिर्फ ये जो है एकमात्राकालिक, इनको जो है केवल ह्रस्व संज्ञा होगी। तो अण् के द्वारा ये जो पूरे अष्टादश भेद का ग्रहण हुआ है उससे क्या होने लगेगा कि अब ऊ जो है अपने सवर्णों का ग्राहक होकर सभी को ह्रस्व और दीर्घ प्लुतम सभी को ह्रस्व संज्ञा करवाएगा। आप तपरकरण कर नहीं पाएंगे यहाँ पर, तपरस्तत्कालस्य, क्योंकि आप तपरकरण करेंगे तो ऐसा तो होगा नहीं, तो ह्रस्व दीर्घ को छोड़ जाएंगे आप, संज्ञा तो होगी नहीं उनकी, तो तपरकरण होगा नहीं, और अण् के द्वारा ये सारे का आक्षेप हो गया, तो ये दूसरा दोष है। अवगतम? तो इन दोनों का समाधान, जो पहला जो काल शब्द का इस्तेमाल क्यों किया, अगर करते भी हैं तो इस दोष का कैसे वारण करेंगे, इन दोनों को समाधान देते हैं।
कालग्रहणम, नहीं कालग्रहणम इन सभी दोषों का वारण करने के लिए। कैसे? उकारः अण्, अण् सवर्णान् गृह्णाति इति दीर्घप्लुतयोः ह्रस्वसंज्ञा कथं वार्यते इति आक्षेपः कृतः। अवगतं वा? उकारः अण् एकमात्राकालिकः उकारः अण् अस्ति, सः सवर्णान् गृह्णाति इति कारणेन दीर्घप्लुतयोः अपि ह्रस्वसंज्ञा स्यात्, सा कथं वार्यते? एवं वार्यते, कालग्रहणात् वार्यते। कथं? कालग्रहणे हि येषाम् एताः संज्ञाः विधीयते येषाम् एताः संज्ञाः विधीयते तेषां यथाक्रमम् एकमात्रिकत्व द्विमात्रिकत्व त्रिमात्रिकत्वानि विशेषणानि लभ्यन्ते। इत्युक्ते तत्र प्रश्लेषनिर्देशः कृतः, एवं वा? तत्र प्रश्लेषनिर्देशः कस्य? ऊ इत्यत्र प्रश्लेषनिर्देशः अस्ति, एवं वा? उ ऊ ऊ इति एतेषां प्रश्लेषः ऊ इति। इदानीं काल इति शब्दः अनयोः, क्षम्यतां, काल इति शब्दः वर्तते, स इदानीम् एकमात्रिकत्व इत्युक्ते तत्र ऊ इति तत्र वर्णः अपेक्षितः नास्ति, अपि तु कालः, एवं वा? एकमात्रा कालः, उच्चारणकालः इत्युक्तम्। पूर्वं कथम् उकारस्य व्याख्यानं कथं कृतम्? ऊ इति तत्सहिचरितः उच्चारणकालः इति व्याख्यानं कृतं वर्तते। इत्युक्ते ऊ इत्युक्ते एकमात्राकालः, ऊ इत्युक्ते द्विमात्रा, ऊ इति त्रिमात्रा। एकमात्रिकत्व द्विमात्रिकत्व त्रिमात्रिकत्व इति एतानि विशेषणानि भवन्ति। कस्य? काल इति शब्दस्य। इत्युक्ते एकमात्रिकत्व अवच्छेदक अवच्छिन्नः अयं कालः, एकमात्रिकत्वविशिष्टः कालः इत्यर्थः। एकमात्रिकत्वेन यः अवच्छेदकः, एकमात्रिकत्वरूप अवच्छेदकावच्छिन्नः अयं कालः, अयं कालः अवच्छिन्नः वर्तते, इत्युक्ते विशिष्टः वर्तते। केन विशिष्टः इति चेत् एकमात्रिकत्वावच्छेदकेन अवच्छिन्नः, विशेषणेन। अवच्छेदकः इत्युक्ते विशेषकः, अवच्छिन्नः विशिष्टः। एकमात्रिकत्व इस विशेषण के द्वारा विशिष्ट जो काल है उसको हम ह्रस्व ये संज्ञा देंगे। द्विमात्रिकत्व अवच्छेद द्विमात्रिकत्वावच्छेदकावच्छिन्नः यः कालः यस्य अचः सः दीर्घः, त्रिमात्रिकत्वावच्छेदकावच्छिन्नः कालः यस्य अचः सः प्लुतः इति क्रियते। तदा उकारः सवर्णान् गृह्णाति इति यद्यपि अयं ह्रस्वः उकारः दीर्घं प्लुतं च गृह्णाति, परन्तु एकमात्रिकत्वावच्छेदकावच्छिन्नः कालः दीर्घस्य नास्ति, द्विमात्रिकस्य नास्ति। अवगतं वा? पुनः वदामि। इत्युक्ते एकमात्रिक, द्विमात्रिक और त्रिमात्रिक ये सारे विशेषण हो जाएंगे किसके? काल इस शब्द के। विशेषण का मतलब क्या हुआ? इनके द्वारा विशिष्ट काल। काल ऐसा है जो एकमात्रिकत्व इससे विशिष्ट है। तो एकमात्रिकत्व जो है वो उसका विशेषक है और उस विशेषक के द्वारा ये काल विशिष्ट हुआ है। तो एकमात्रिकत्व विशिष्ट जो काल है अथवा एकमात्रिकत्व विशेषण के द्वारा विशिष्ट जो काल है उसको ही ऐसा जिसके उच्चारण काल है वो ह्रस्व संज्ञक होंगे। तो अब एकमात्रिकत्व काल अगर है तो वो ह्रस्व होगा। अब अण् के द्वारा जो ह्रस्व दीर्घ प्लुत इन तीनों का ग्रहण हो रहा था उनमें एकमात्रिकत्व विशिष्ट किन किन के हैं? उ उ उ उ उ सानुनासिक निरुनासिक। उ के तीन भेद, निरुनासिक सानुनासिक उकार के तीन भेद, एक मात्रा काल। तो सिर्फ उन्हीं को ह्रस्व संज्ञा होगा।
ह्रस्व ये संज्ञा होगी। दूसरे जो अण के द्वारा गृहीत होते हुए भी दीर्घ और प्लुत जो है वो, क्योंकि उनके जो काल है वो एकमात्रिकत्व अवच्छेदकावच्छिन्न काल नहीं है, वो द्विमात्रिकत्वावच्छेदकावच्छिन्नः कालः ऊकारस्य, अतः तेषां ह्रस्वसंज्ञा न भवति। अवगतं वा? आम् अवगतम्। हाँ, तथा हि कालग्रहणे सति प्रत्येकं वाक्यपरिसमाप्तौ क्रियमाणायां त्रयः बहुव्रीहयः भवन्ति। उः कालः यस्य सः उकालः, ऊः कालः यस्य सः ऊकालः, ऊः कालः यस्य सः ऊः कालः इति। अत्र ऊ इत्युक्ते एकमात्रिककालः, यस्य सः उकालः ह्रस्वः। ऊः कालः, ऊ इत्यत्र कः अभिप्रेतः अर्थः? द्विमात्रिकत्व, विशिष्टः यः कालः यस्य अस्ति सः अच ऊ कालः दीर्घः एवं प्लुतः। अवगतं वा? कालग्रहणम् अवश्यं करणीयं, नो चेत् एते दोषाः भवन्ति। अवगतं वा? येषां यथाक्रमम् एकमात्रिकत्व एकमात्रिक द्विमात्रिक त्रिमात्रिकाः अचः अन्यपदार्थाः। अन्यपदार्थाः अपि एते एकमात्रिकत्व द्विमात्रिकाः, एकमात्रिक द्विमात्रिक त्रिमात्रिकाः अचः अन्यपदार्थाः। तेन यस्मात् मात्रक एव अचः उ इत्येतत् सहचारिण्या उच्चारणक्रियायाः तुल्यक्रियाः तुल्यकालः एवं द्विमात्रिक एव अचः ऊ इत्येतत् सहचारिण्या उच्चारणक्रियायाः तुल्यकालः सः ऊकालः इति। एवं त्रिमात्रिक एव अचः ऊ इत्येतत् सहचारिण्या उच्चारणक्रियायाः तुल्यकालः स ऊकालः। अचः ते किं भवन्ति? ह्रस्वदीर्घप्लुताः इत्येवं संज्ञकाः भवन्ति। एवं च सति मात्रापरिमाणस्य अचः ह्रस्वसंज्ञा विधीयमाना सत्यपि उकारेण नाम अण दीर्घप्लुतयोः ग्रहणे तयोः दीर्घप्लुतयोः न भवति ह्रस्वसंज्ञा, न हि तौ मात्रापरिमाणौ। नाम तपरकरणेन यत् प्रार्थ्यते तत् कालशब्देन क्रियते। तपरकर्ण से जो प्राप्त होता था, तपरकरणे से क्या होता था? वही काल मिलते थे। अब क्योंकि यहाँ तपरकर्ण तो कर नहीं पाएंगे, क्योंकि हमें तीनों का ग्रहण चाहिए। ह्रस्व दीर्घ प्लुत, एकमात्रिक द्विमात्रिक त्रिमात्रिक, ये तीनों कालों का यहाँ पर अपेक्षा है। तो तपर करने से तो समस्या ही होगी, तो तपर नहीं किया, परंतु काल शब्द का उच्चारण करके उसमें जो प्रश्लेषण किया है ऊ ऊ ऊ, हाँ, उसके एक एक के साथ काल शब्द का विशेष विशेषण भाव करते गए हैं। हाँ, जो ह्रस्व ऊ है उसके समान काल है जिसका, दीर्घ जो ऊकार है जो द्विमात्रा कालिक है तो उसके समान काल है जिसका, जो प्लुत है त्रिमात्रा कालिक उसके समान काल है जिसका। तो ऐसे काल शब्द का प्रत्येक के साथ वाक्य परिसमाप्ति करके ऐसे एक मात्रा कालिक को ह्रस्व, द्विमात्रा कालिक को दीर्घ, त्रिमात्रा कालिक को प्लुत। तो एवं तत्र अण्त्वेन दीर्घप्लुतयोः ग्रहणे अपि तयोः दीर्घप्लुतयोः ह्रस्वसंज्ञा न भवति। कुतः? न हि तौ मात्रापरिमाणौ। अवगतं वा? इदमेव सर्वं मनसि निधाय कालग्रहणं किमर्थम् इति चेत् कालग्रहणं परिमाणार्थम् इति वदति वृत्तिकारः। कालग्रहणम् अत्र एवमर्थं कृतं, कालशब्दस्य अभावे एते दोषाः भवन्ति। विनापि कालशब्दं भवन्तः अच् इत्यस्य विशेषविशेषणभावेन यथा संख्यमनुदेशसमानाम् इति संख्यातानुदेशोऽपि अस्ति, किमर्थं कालग्रहणम् इति आक्षेप्तुं भवन्तः प्रभवन्ति, परन्तु असति कालग्रहणे परिमाणं विशिष्टं न भवति।
दीर्घप्लुतयोः अपि तत्र ह्रस्वसंज्ञा स्यात्, अतः कालग्रहणम् अवश्यं करणीयम्। अवगतं वा? आम्। एतेन कालग्रहणं किं? कालग्रहणं परिमाणार्थं कृतं। दीर्घप्लुतयोः ह्रस्वसंज्ञा मा भूत्। अण्त्वेन दीर्घस्य प्लुतस्य च ग्रहणमस्ति, एवं वा? उकारः ह्रस्वः एकमात्राकालिकः उकारः, सः अण् अस्ति, अतः ह्रस्वं दीर्घं प्लुतं च गृह्णाति। अतः दीर्घप्लुतयोः अण्त्वेन ह्रस्वसंज्ञा प्राप्ता आसीत्, स इदानीं कालग्रहणात् वारिता भवति। दीर्घप्लुतयोः ह्रस्वसंज्ञा मा भूत्। उदाहरणं किम्? आलूय प्रलूय। आलूय प्रलूय इत्यत्र किं स्यात्? ह्रस्वस्य पिति कृति तुक् इति यदि दीर्घस्यापि ह्रस्वसंज्ञा स्यात् तदा ह्रस्वस्य पिति कृति तुक् इति तुगागमः स्यात्। आलूत्य प्रलूत्य इति स्यात्, एवं वा? आलूय प्रलूय इत्यत्र अस्य दीर्घसंज्ञापि अस्ति, तेनैव सह ह्रस्वसंज्ञापि अस्ति। यदि कालग्रहणं नास्ति तदा, यदि कालग्रहणं नास्ति सूत्रे अण् सवर्णान् गृह्णाति इति एकमात्राकालिकः उकारः सः दीर्घं प्लुतं च गृह्णाति इति कृत्वा दीर्घस्यापि यदि ह्रस्वसंज्ञा भवति तदा आलूय इत्यत्र ऊकारस्यापि तुगागमः स्यात्, दीर्घस्यापि। दीर्घः ह्रस्वसंज्ञकः अपि अस्ति इति। आलूय प्रलूय इत्यत्र ह्रस्वस्य पिति कृति तुक् इति तुक् स्यात्, इदानीं तुग् न भवति कालग्रहणे सति। अस्तु, अज्ग्रहणं किमर्थं? वाङ्काल इव कालः यस्य, सः अच् इत्येव किमर्थं वक्तव्यम्? आलूय में वो ल्यप प्रत्यय पित है, इसीलिए अगर ह्रस्वस्य पिति कृति तुक् इति वो लू का भी ह्रस्व संज्ञा हो गया तो तुक होगा। आलूत्य इति स्यात्। आलूत्य, सत्यं साधु। ऊकारस्यापि ह्रस्वसंज्ञा स्यात् खलु। यदि कालग्रहणं नास्ति अस्मिन् सूत्रे, कालग्रहणं नास्ति तो वाक्यपरिसमाप्तिः नास्ति। इत्युक्ते क्षम्यताम्, उ ऊ ऊ एतेषां त्रयाणां ह्रस्वः दीर्घः प्लुतः इति संज्ञाः भवन्ति इत्युक्तं। तत्र यः ह्रस्वः उकारः अस्ति सः अण् अस्ति, अतः सः अष्टादशानां भेदान् गृह्णाति। दीर्घस्य प्लुतस्य च ह्रस्वसंज्ञा अस्ति इति वदति। दीर्घस्य दीर्घसंज्ञा भवति, प्लुतस्य प्लुतसंज्ञा भवति, परन्तु दीर्घप्लुतयोः ह्रस्वसंज्ञा अपि अस्ति इति वदति। तेन ह्रस्वस्य पिति कृति तुक् इति ऊकारस्य दीर्घसंज्ञकस्य ऊकारस्य अपि भवति। कुतः? दीर्घस्य ह्रस्वः इत्यपि संज्ञा अस्ति इति कृत्वा तत्र तुगागमः स्यात्। इदानीं कालग्रहणे कृते न भवति। अस्तु, इदानीम् अज्ग्रहणं किमर्थम् इति चेत् अज्ग्रहणं संयोगात् समुदायनिवृत्त्यर्थम्। प्रतक्ष्य प्ररक्ष्य, अत्र ह्रस्वाश्रयः तुग्मा भूत्। अत्र ककारशकारयोः किमस्ति? संयोगः अस्ति। अयन् संयोगः समुदायरूपः वर्तते, एवं वा? संयोगरूपसमुदायः। अस्य कः कालः? उच्चारणकालः उकाले एकमात्राकालः। अर्धमात्राकालः ककारस्य, अर्धमात्राकालः षकारस्य, अनयोः मिलित्वा एकमात्राकालः उकालः। उकालः अस्ति। उकालः किं भवति? ह्रस्वसंज्ञको भवति इति कृत्वा तस्य क्ष इत्यस्य किं स्यात्? ह्रस्वसंज्ञा स्यात्। ह्रस्वसंज्ञा स्यात्। ह्रस्वसंज्ञायां च सत्यां ह्रस्वस्य पिति कृति तुक् इति तुगागमः स्यात्।
अवगतं वा? आम् अच् इति अन्यपदार्थः अपि अत्र अपेक्षणीयः। हम्म। ऊकालः अच् इति वक्तव्यं, नो चेत् वाङ्काल इव कालः यस्य इति चेत् संयोगात्मकस्य व्यञ्जनस्यापि भवति ऊकालः, एवं वा? अयमेकः। अपरः कः इति चेत् तित उच्छत्रम्। तित उ इति एकं पदं, छत्रम् इति अपरं पदं। तित उ छत्रम् इति। अत्र उकारः अन्यत् तकारोत्तरः अकारः। तित उ अकार उकारयोर्मध्ये कः कालः? अकारः एकमात्राकालिकः, उकारः एकमात्राकालिकः। अनयोः किं भवति? समुदायः द्विमात्राकालिकः, ऊकालः, एवं वा? पदान्ते ह्रस्वः अस्ति इति वक्तव्यं वा, अथवा पदान्ते दीर्घः अस्ति इति वक्तव्यं वा? यदि अन्यपदार्थः अच् इति नोच्यते तदा पदान्ते दीर्घः अस्ति इति वक्तव्यम्, एवं वा? पदान्ताद्वा दीर्घात् पदान्ताद्वा इति, पदान्ताद्वा इति विकल्पितः तुक् स्यात्। किमिष्यते? छेच इति नित्यं तुगिष्यते। पदान्ताद्वा इति दीर्घात् इत्यस्य अनन्तरं पदान्ताद्वा इति विकल्पितः तुक् स्यात्। कुतः इति चेत् अत्र विवरणं दत्तमस्ति वा? प्रत्यक्ष समासेन पूर्वे तोल्यप् प्रत्यक्ष ककारशकारः अनयोर्मध्ये अर्धमात्र। अत्र द्वयोः अर्धमात्रयोः हलोः संयोगसंज्ञिनोः उकालत्वम् अस्ति इति असति अज्ग्रहणे ह्रस्वसंज्ञा स्यात्। ततश्च ह्रस्वाश्रयः तुक् प्रसज्येत। कारशकारस्य अनन्तरं तुक् इति स्यात्। अयम् एकः दोषः। साधु। तित उच्छत्रम्। अत्र तित उ छत्रम् इति एवं स्थितिः। अत्र अ उ तित उ। अत्र अकार उकारयोर्मध्ये कः कालः इति चेत् दीर्घः, एवं वा? ऊ कालः एकमात्राकालः अकारस्य, एकमात्राकालः उकारस्य। अत्र अकारोकारयोः अचोः समुदायस्य ऊकालत्वम् अस्ति इति दीर्घसंज्ञा स्यात्। कुत्र? एतेषां दीर्घ इति संज्ञा स्यात्। ततश्च पदान्ताद्वा इति विकल्पितः तुक् प्रसज्येत। तित उ छत्रं, तित उच्छत्रम् इति रूपद्वयं स्यात्। तुक् ग्रहितमेकं रूपं, तुक् सहितमेकं रूपम् इति रूपद्वयं स्यात्। किम् इष्यते? तित उच्छत्रम् इति एकमेव इष्यते। छेच इति एकं सूत्रं। ह्रस्वस्य प्रतिकृति तुक् छेच, दीर्घात् पदान्ताद्वा, एवं क्रमः अस्ति वा तत्र? तितवु में वो पहले से संधि होके तितो नहीं बनेगा? नहीं बनेगा, वहां पर एक आकार का लोप हुआ है, वो स्थानीय भाव से वापस आ जाएगा। वो अच्छा। तिति उ लिख दिया हमने, तो वैसे यहाँ तिता उ। हाँ, तो एवं च अज्ग्रहणे तो सति दीर्घसंज्ञा न भवति। कुतः? अच् समुदायस्य अज्ग्रहणेन अग्रहणात्। अच् समुदायः अच्संज्ञकः नास्ति, केवलः अज्वर्णः एव अच्संज्ञकः, एवं वा? केवलः उकारः अच्संज्ञकः, अकारः अच्संज्ञकः। अनयोः समुदायः अच्संज्ञकः अस्ति वा? अस्ति वा तथा? समुदायः अच्संज्ञा नास्ति। समुदायस्य अच् इति संज्ञा नास्ति, एकैकस्य अच्संज्ञा भवति। यदि अन्यपदार्थः न उपादीयते सूत्रे, ऊकालः अच् इति अन्यपदार्थः न उपादीयते, तदा समुदायस्य ऊकालत्वम् अस्ति इति कारणेन पदान्ताद्वा इति विकल्पितः तुक् स्यात्। किमिष्यते? छेच इति नित्यं तुगिष्यते, स न प्राप्नोति। अवगतं वा? अस्तु। ह्रस्वदीर्घप्लुतप्रदेशः कुत्र कुत्र दृश्यते? ह्रस्वोनपुंसके प्रातिपदिकस्य अत्र ह्रस्वविधानम् अस्ति। अकृत्सारधातुकयोर्दीर्घः, दीर्घसंज्ञा अत्र विहिता।
दीर्घम् अत्र विधीयते। दीर्घः अत्र विधीयते। वाक्यस्य टेः प्लुत उदात्तः इति अत्र प्लुतः इति संज्ञा विहिता वर्तते अस्मिन् सूत्रे। प्लुतविधानम् अत्र द्रष्टुं शक्यते। अष्टमाध्यायस्य तृतीयपादस्य तत् प्रकरणं वर्तते। वाक्यस्य टेः प्लुत उदात्तः इति तत् प्रकरणं प्लुतविधानकं प्रकरणं वर्तते। एतेन ऊकालोज्झ्रस्वदीर्घप्लुतः इति सूत्रं परिसमाप्तम्। अस्तु, अग्रे अचश्च इति द्वितीयं सूत्रम्। अचश्च इति कीदृशं सूत्रमिदं? संज्ञासूत्रं वा परिभाषासूत्रं? परिभाषासूत्रं साधु। परिभाषासूत्रं वर्तते। कीदृशं परिभाषासूत्रम्? अर्थोपस्थापकं वा पदोपस्थापकं वा? स्थाने निर्देशं करोति। स्थाने निर्देशं करोति। तत्र पदम् उपस्थापयति। यथा इको गुणवृद्धि इति सूत्रं यथा पदम् उपस्थापयति। इकः इति एकं षष्ठ्यन्तं पदम् उपतिष्ठते इति वदति। एवम् अचः इति षष्ठ्यन्तं पदम् उपतिष्ठति, पदम् उपस्थापयति। पश्यामः। पदच्छेदः अचः इति षष्ठ्यन्तस्य अनुकरणं प्रथमान्तम्। अचः इति प्रथमबहुवचनं न, षष्ठी एकवचनमपि न, षष्ठी एकवचनान्तस्य अनुकरणम् अचः इति। अवगतं वा? अचः इति षष्ठ्यन्तस्य अनुकरणं क्रियते। इदानीम् अहं वदामि, देवदत्तः राम इति, अथवा क्षम्यतां, देवदत्तः रामस्य इति आह। इदानीं मम वाक्ये देवदत्तः रामस्य इति आह इत्यत्र रामस्य इत्यत्र का विभक्तिः? षष्ठी। साधु न, असाधु, प्रथमा विभक्तिः। कुतः? अनुकरणं क्रियते मया। देवदत्तः तस्य अनुकरणं करोति, तथा सम्बन्धः नास्ति इति वा? एक्साक्ट्लि, अहं केवलम् अनुकरणं करोमि, तस्य सम्बन्धः अभिप्रेतः इति न, केवलः शब्दः अभिप्रेतः। एकः देवदत्तः रामस्य पुस्तकम् इति वदति, तम् अहम् अनुकरोमि। अयं देवदत्तः रामस्य इति आह। इदानीम् इति शब्दमहिम्ना रामस्य इति आह। देवदत्तः आह कः? देवदत्तः रामस्य इति आह। इदानीं रामस्य इत्यस्य का विभक्तिः? अत्र का विभक्तिः इति चेत् प्रथमा विभक्तिः, षष्ठीविभक्तिः न। कुतः? अहम् अनुकरोमि। षष्ठ्यन्तं यः देवदत्तेन उच्चारितं यत् षष्ठ्यन्तं पदमस्ति तस्य केवलम् अनुकरणम् अहं करोमि। अतः अत्र प्रथमा विभक्त्यन्तम्। एवम् अत्रापि अचः इति षष्ठ्यन्तस्य अनुकरणम् अचः इति अर्थः करणीयः। इत्युक्ते अचः इति षष्ठ्यन्तं पदं गच्छति, यत्र यत्र ह्रस्वः दीर्घः प्लुतः इति संज्ञाः विधीयन्ते, अथवा यत्र यत्र ह्रस्वः विधीयते, दीर्घः विधीयते, प्लुतः विधीयते, तत्र अचः इति षष्ठ्यन्तं पदं गच्छति। तत्र षष्ठीविभक्त्यन्तेन सह अथवा षष्ठीविभक्त्यन्तं सत् तत्पदं गच्छति, षष्ठ्यन्तं पदं गच्छति। अचः अचः अचः, अचः दीर्घः, अचः ह्रस्वः, अचः प्लुतः इति। केवलम् अच् न गच्छति, षष्ठ्यन्तेन सह गच्छति। अवगतं वा? वृत्तिं पश्यामः तदा, अथवा उदाहरणं पश्यामः तदा स्फुटं भवति। परिभाषेयं स्थानिनियमार्थ। स्थानी निर्दिष्टा नास्ति यत्र यत्र, तत्र स्थानिनियमनं करोति इयं परिभाषा। परिभाषेयं स्थानिनियमार्थ। ह्रस्वदीर्घप्लुताः स्वसंज्ञया शिष्यमाणाः अचः एव स्थाने वेदितव्याः। अवगतं वा? ह्रस्वदीर्घप्लुताः स्वसंज्ञया शिष्यमाणाः
यथा गुणवृद्धिशब्दाभ्यां यत्र गुणवृद्धिः विधीयेते इति उच्यते तद्वत् ह्रस्वदीर्घप्लुताः यदा स्वसंज्ञया शिष्यमाणाः भवन्ति ह्रस्वो भवति इति ह्रस्वविधानं स्यात् अकारो भवति इति ह्रस्वविधानं न स्यात् अकारः यद्यपि एकमात्राकालिकः परन्तु तत्र मुख्यः कः इति चेत् अकारः अकारात्मकः आदेशः परं तत्र गौणरूपेण एकमात्राकालिकत्वं वर्तते तस्मिन् आदेशे परन्तु स विवक्षितः नास्ति एवं वा उदाहरणार्थं त्यदादीनामः इति विधीयते त्यदादीनां शब्दानां किं भवति विभक्तौ परतः अकारादेशो भवति इति उच्यते त्यदादीनाम् अह इदानीम् अयम् अकारः अकारे के गुणाः सन्ति अस्मिन् अकारे एकमात्राकालिकत्वं निरनुनासिकत्वम् उदात्तत्वम् एवं सर्वमस्ति वा अकारे विधीयमाने अकारे न एते गुणाः सन्ति वा एकमात्राकालिकत्वमस्ति वा अयम् अननुनासिकः अथवा निरनुनासिकः अस्ति वा अयम् अकारः अयमपि गुणः निरनुनासिकोऽपि गुणः उदात्तः अथवा स्वरितः अथवा अनुदात्तः यः कोऽपि स्यात् तत्र उदात्त अनुदात्त स्वरितानां मध्ये एकस्वरः तत्र स्यात् एवं च तत्र एते सन्ति गुणाः एकमात्रिकत्व निरनुनासिकत्व एवं उदात्तत्वादि परन्तु ते प्रधानभूताः न एवं वा विधीयमानः अकारः यद्यपि ह्रस्वसंज्ञकः परन्तु ह्रस्वत्वेन विवक्षितः नास्ति अकारः अकाररूपेण विवक्षितः अत्र एवं वा अतः त्यदादीनामः इत्यत्र अकारः यद्यपि ह्रस्वसंज्ञकः अस्ति परन्तु ह्रस्वः भवति इति तत्र आदिष्टः नास्ति अतः इयं परिभाषा न गच्छति अचश्च इति परिभाषा तत्र न गच्छति त्यदादीनाम् अचः स्थाने अकारादेशो भवति इति नास्ति सूत्रार्थः तत्र त्यदादीनाम् विशिष्टस्य भवति वा इत्युक्ते अचः विशिष्टस्य एव तत्र प्रसक्ति भवति तथा अस्ति ह्रस्वसंज्ञाद्वारा ह्रस्वस्य विधानं स्यात् अस्तु शब्दमुच्चार्य ह्रस्वसंज्ञाम् उच्चार्य ह्रस्वस्य विधानं स्यात् त्यदादीनामः इत्यत्र ह्रस्वः विधीयते यद्यपि अकारः ह्रस्वगुणयुक्तः परन्तु ह्रस्वः भवति इति विहितः नास्ति अकारो भवति इति विहितः त्यदादीनामः इत्यत्र एवं वा यद्यपि अयम् अकारः ह्रस्वगुणयुक्तः तथापि ह्रस्वः भवति इति उच्चार्य अकारस्य विधानं नास्ति केवलः अकारः विहितः अतः अचश्च इति परिभाषासूत्रं तत्र न गच्छति तेन किं साधितं त्यदादीनाम् अङ्गानाम् अकारः विधीयमानः अचः स्थाने न भवति अपि तु अन्त्यस्य स्थाने तकारस्य दकारस्य यस्य कस्यापि स्थाने भवति इदानीं तत् इति शब्दः वर्तते तत् इति प्रातिपदिकं तस्य अकारः त्यदादीनामः इति अकारः कुत्र भवेत् अतश्च इति परिभाषा तत्र गच्छति चेत् कुत्र स्यात् अकारादेशः अकारस्य स्थाने अकारादेशः स्यात् सः इति रूपं सिद्ध्यति वा तदा न सिद्ध्यति खलु अतः तकारस्य स्थाने अकारादेशः विधीयते परन्तु ह्रस्वसंज्ञकः यद्यपि ह्रस्वगुणयुक्तः यद्यपि अयम् अकारः परन्तु विधानवेलायां ह्रस्वशब्देन विहितः नास्ति ह्रस्वः भवति इत्युक्त्वा तत्र त्यदादीनां ह्रस्वकारः इति उक्तं वा नास्ति अत्र तु केवलं त्यदादीनाम् अह इत्येव विहितम् अतः स्वसंज्ञया शिष्यमाणाः यत्र दीर्घः भवति इत्युक्त्वा दीर्घविधानं ह्रस्वः भवति इति उच्चार्य ह्रस्वविधानं प्लुतो भवति इति उच्चार्य यत्र प्लुतविधानं भवति तत्र एते ह्रस्वदीर्घप्लुताः अच एव स्थाने भवन्ति अन्यस्य स्थाने न भवन्ति इति
पर इसमें जैसे एक डाउट है, हल में तो सबका अर्धमात्रा ही है, उसमें सत्यम, ह्रस्व दीर्घ प्लुत हो ही नहीं सकता है। होंगे नहीं, हाँ जी। तो इसका कहने का जरूरत क्या है इसका? हाँ, वही तो, हाँ, कुछ व्यंजनों को अजादेश किया जाता है। ओके। कुछ हाँ, जगहों पे स्थानीय ऐसे होते हैं जहां पर दीर्घ का विधान किया जाता है, कुछ अच्छा। स्थानियों को ह्रस्व का विधान किया जाता है। ये हाँ, ह्रस्व दीर्घ प्लुत ये यद्यपि अजादेश ही है, परंतु हाँ, अजादेश को हमने दो भागों में विभक्त कर दिया है। एक ह्रस्व दीर्घ प्लुत इस शब्द के द्वारा अजादेश, दूसरा अजादेश ऐसा जो स्वरूपतः अकारो भवति, हाँ, पतिमत्रि ऋभुक्षाम आत आकारादेशो भवति, हाँ, ईद्यति ईकारादेशो भवति। ऐसे अच का स्वरूप से ही निर्देश आदेश करते हैं कुछ जगहों पे, कुछ जगहों पे हम उनके गुणों के साथ आदेश करते हैं, दीर्घ भवति ह्रस्वो भवति प्लुतो भवति इति कृत्वा। इन दो जगहों पे जब आदेश अजादेश ह्रस्व दीर्घ प्लुत गुण के द्वारा आदेश किए जा रहे हैं, कुछ जगहों पे स्वरूपतः आदेश किए जा रहे हैं। तो इनमें ये ह्रस्व दीर्घ प्लुत ये जो है ये अच के स्थान में ही आदेश हो, ये चाहते हैं हम। ये जो स्वरूपतः आदेश कर रहे हैं हम लोग साक्षात ईकार का अकार का आकार का जो स्वरूपतः आदेश करते हैं, तो वहां पर हम क्या चाहते हैं, उसको जहां पर बोला जा रहा है वहां पर हो जाए, या कहीं कहीं अलोन्त्यस्य, कहीं कहीं उस स्थानीय का भी निर्देश कर देते हैं। तो कुछ जगहों पे स्थानीय निर्देश है, कुछ जगहों पे जहां पर नहीं है वहां पर अलोन्त्यस्य ये तो स्थानीय निर्देश करता ही है। तो वहां कोई स्थानीय नियम नहीं है, यहीं पर हो स्वरूपतः आदेश करते हैं अचों का अजादेश, वो उसी स्थान में हो, ये कोई नियम जहां पर है, जहां पर वहां पर स्थानीय निर्देश है वहां पर हो जाएगा। परंतु ये जो गुण रूप से आदेश करते हैं ह्रस्व दीर्घ प्लुत, ये जो गुण है अचों का, उनके द्वारा अजादेश जहां करते हैं वहां तो हम केवल अच के स्थान में ही उसको आदेश हुआ हुआ देखना चाहते हैं। तो उसके लिए ये सूत्र कर दिया हमने, जहां पर स्वसंज्ञया यत्र स्वसंज्ञया ह्रस्व दीर्घ प्लुतानां विधानं वर्तते तत्र एते ह्रस्वादयः अचा एव स्थाने भवन्ति, अन्यस्य स्थाने न भवन्ति। यत्र संज्ञा द्वारा नास्ति विधानम् अजादेशः, अजादेशः स्वसंज्ञया न विधीयन्ते, तत्र यस्य ते उक्ताः ते तस्य भवन्ति। उदाहरणं पश्यामः, वक्ष्यति ह्रस्वोनुपुंसके प्रातिपदिकस्य इति। ह्रस्वोनुपुंसके प्रातिपदिकस्य अस्य उदाहरणं किं? रै इति शब्दः, तस्य अतिरि कुलं, राजमतिक्रान्तः धनमतिक्रान्तं कुलं, रै इत्युक्ते धनम् ऐश्वर्यं, तम् अतिक्रान्तम् एकं कुलम् अतिरि इति भवति। अत्र अतिरै इति पदम्, अतिरै इत्यस्य ह्रस्वो भवति इति उच्यते। ह्रस्वः कस्य स्थाने स्यात्? अचः स्थाने स्यात्, ऐकारस्य स्थाने ह्रस्वो भवति। एचैघ्रस्वादेशे इति पठितमस्माभिः। अतः ह्रस्वः कः भवति? इकारः भवति, रि इति भवति। नौ अतिनु, नावम् अतिक्रान्तम् इति अतिनु, नौ इत्यस्य ह्रस्वः भवति नु इति। अचः एव भवति ह्रस्वः। गो उपगु, गो समीपम् उपगु, अत्र ओकारस्य ह्रस्वः भवति उकारः। अत्र अचश्च इति परिभाषा गच्छति, अतः अजन्तस्य अङ्गस्य ह्रस्वः भवति, न हलन्तस्य अङ्गस्य, अथवा अजन्तस्य ह्रस्वो भवति। अङ्गम् इति नास्ति, अत्र अङ्गम् इति अपेक्षा नास्ति, अजन्तस्य ह्रस्वो भवति, हलन्तस्य न इति सूत्रात्। ह्रस्वोनुपुंसके प्रातिपदिकस्य इत्यस्य सूत्रार्थः कः? प्रातिपदिकान्तस्य कीदृशस्य? अजन्तस्य प्रातिपदिकान्तस्य ह्रस्वो भवति नपुंसके विद्यमानस्य इति उच्यते। तेन अचः इति किं? सुवाक्। इदानीम् इदं प्रातिपदिकं नपुंसके विद्यमानम् अस्ति, यस्य ब्राह्मणकुलस्य वाक् सुवाक् अस्ति,
शोभनावाक् अस्य ब्राह्मणकुलस्य, परन्तु ब्राह्मणकुलं यदस्ति तत् सुवाक्, परन्तु सुवाक् इति प्रातिपदिकम् अजन्तं नास्ति, अतः अत्र ह्रस्वविधानं न भवति। अवगतं वा? इदमेकं प्रयोजनं ह्रस्वविधानस्य। द्वितीयं किं? यत्र दीर्घः विधीयते, कुत्र अकृत्सार्वधातुकयोः दीर्घः, तत्रापि इयं परिभाषा गच्छति। कृद्भिन्नसार्वधातुकभिन्नस्य अजन्तस्य अङ्गस्य दीर्घो भवति इति उच्यते। तेन चीयते, श्रूयते, अत्र दीर्घः भवति, अजन्तम् अस्ति इति कारणेन। अत्र अचः इति अस्ति, अतः अजन्तस्य अङ्गस्य दीर्घः, न हलन्तस्य। तेन किं साधितं? भिद्यते, छिद्यते इत्यत्र किं भवति? अजन्तमङ्गमस्ति वा? भिद् नास्ति, अतः अजन्तस्य हलन्तमस्ति, अतः अत्र दीर्घः न भवति। अवगतं वा? एवमेव प्लुतविधानं वाक्यस्य टेः प्लुत उदात्तः इति प्लुतविधानं वर्तते। वाक्यस्य टेः प्लुत उदात्तः इति देवदत्ता यज्ञदत्ता इति वाक्यान्ते विद्यमानस्य अजन्तस्य प्लुतो भवति, अथवा टेः यः अच्, टिभागस्य यः अच्, टी इत्युक्ते अचोन्त्यादिटि, एवं वा? अचोन्त्यादिटि, अचां मध्ये यः अन्त्यः सः आदिः यस्य, तत्समुदायस्य टी इति संज्ञा अस्ति। तत्र व्यञ्जनमपि अस्ति, अजपि अस्ति टिभागे, टी इति संज्ञाकरणे, एवं वा? अत्र देवदत्ता यज्ञदत्ता इत्यत्र अकारः एव अस्ति, स एव टी संज्ञकः, अत्र महान् क्लेशः नास्ति। परन्तु टिभागस्य अचः प्लुतो भवति, न तु हलः। उदाहरणम् अत्र पश्यन्तु, अग्निचित् सोमसुत्, अग्निचित् सोमसुत् इत्यत्र तकारस्य प्लुतो न भवति, यद्यपि अयं तकारः अपि टिसंज्ञकः। चित् इति इत् इति पदम्, इत् इति भागः टिसंज्ञकः, एवं वा? अग्निचित् इत्यत्र इत् इति भागः टिभागः, अस्य टिभागस्य प्लुतो भवति इत्युक्ते तकारस्य प्लुतो भवति वा इति चेत् न। टिभागान्तर्गतः टिभागस्य अन्तर्गतः यः अच् वर्णः वर्तते तस्य प्लुतो भवति, टिभागस्य अचः प्लुतो भवति। अत्र इ अच् अस्ति, अस्य प्लुतो भवति, अग्निचीत् सोमसूत् इति भवति, तकारस्य न भवति। अवगतं वा? अस्तु, अग्रे स्वसंज्ञया विधाने नियमः। यत्र संज्ञाद्वारा विधानं भवति तत्रैव इदं सूत्रं गच्छति। पूर्वं मया यथा उक्तं तथा अच् इति वर्तते, तत्र स्वसंज्ञया विधाने नियमः इत्यत्र कारणं वदति, अच् इति वर्तते इति। पूर्वतनं सूत्रं किमस्ति? ऊकालोज्झ्रस्वदीर्घप्लुतः इति सूत्रं। तस्मात् सूत्रात् अच् ह्रस्वदीर्घप्लुतः इति एतत् पदद्वयम् अनुवर्तते। अस्मिन् सूत्रे योजयन्तु कथं भवति? अच् अचः इति ह्रस्वदीर्घप्लुतः, अच् अचः च ह्रस्वदीर्घप्लुतः, एवं वा? ह्रस्वदीर्घप्लुताः अच्छन्य अचः एव एताः संज्ञाः, एवं वा? अच्चिति ग्रहणे किं भवति? अच्चिति अनुवर्तमाने ह्रस्वादिशब्दाः, क्षम्यताम्, अतिग्रहणम् अनुवर्तते इति मन्यामहे। अतिग्रहणम् अनुवर्तते, तेन किं साधितं भवति? ह्रस्वादिशब्दाः अनुवर्तमानाः किं भवन्ति? अच एव उपस्थापनम्, अच एव उपस्थानं प्रति न व्याप्यन्ते यस्य स्वयम् उपस्थितत्वात्। भवतु। इदानीं पूर्वतनसूत्रे अच्चिति पदं ह्रस्वदीर्घप्लुतः इति च पदं, तदुभयम् अत्र अनुवर्तते।
ह्रस्वदीर्घप्लुताः के भवन्ति? अजेव भवन्ति, एवं वा? यतः तेषामेव ह्रस्वदीर्घप्लुताः इति संज्ञा विहिता, अचामेव एताः संज्ञाः। पुनः अत्र अचः इति पदं किमर्थम् अपेक्षितम्? अचः अचः इति षष्ठ्यन्तं पदम् अत्र वर्तते, अच् इति ह्रस्वदीर्घप्लुताः इति च तत्र पदं वर्तते उपरि। इदानीं केवलं ह्रस्वदीर्घप्लुताः इति अनुवर्तयन्तु। किमर्थम् अच् इति? यतोहि ह्रस्वदीर्घप्लुताः के भवन्ति? अजेव भवन्ति। पुनः अच् इति पदस्य अनुकरणं नापेक्षते। एवं ह्रस्वदीर्घप्लुताः अचः स्थाने भवन्ति इति वक्तुं शक्यते। ह्रस्वदीर्घप्लुताः अचः भवन्ति, अचः स्थाने भवन्ति इति वक्तुं शक्यते। पुनः अच् इति पदस्य अपेक्षा नास्ति, एवं वा? वस्तुतः अच् ह्रस्वदीर्घप्लुतः इति पदद्वयस्य अनुकरणस्य अपेक्षा नास्ति, केवलस्य ह्रस्वदीर्घप्लुतः इत्यस्य यदि अनुवृत्तिः भवति तर्हि तेन इष्टसिद्धिर्भवति। ह्रस्वदीर्घप्लुताः अचः स्थाने भवन्ति इति। पुनः अच् इति पदस्य अनुकरणं किं साधयति इति चेत् स्वरूपमात्रपदार्थकाः एते। अच् अचः स्थाने भवन्ति। के अच्? ह्रस्वदीर्घप्लुताः इति ये अच्। इत्युक्ते आदेशरूपेण अन्य वर्णानां कृते न भविष्यति पुनः तद्वा? न तादृशं वा? एवमस्ति। अच् अचः स्थाने भवन्ति इति एकं वाक्यं। भवन्तः लिखन्तु कृपया, यतोहि मया तद् न लिखितम् अस्मिन्। कृपया लिखन्तु। एकं वाक्यं तावत् अच् अचः स्थाने भवन्ति। अच् अचः स्थाने भवन्ति इति एकं वाक्यं। द्वितीयं वाक्यं ह्रस्वदीर्घप्लुताः अचः स्थाने भवन्ति। तृतीयं वाक्यं किम्? अच् ह्रस्वदीर्घप्लुताः अचः स्थाने भवन्ति। एवं वा? लिखितं वा? प्रथमं वाक्यम् अच् अचः स्थाने भवन्ति। अस्य किमपि महत् प्रयोजनं नास्ति, एतत् तु त्यजामः। यतोहि अच् अचः स्थाने भवन्ति इति कुत्रापि नोच्यते। अतः प्रथमं वाक्यं परित्यजामः। द्वितीयं वाक्यं किम्? ह्रस्वदीर्घप्लुताः अचः स्थाने भवन्ति। एते ह्रस्वदीर्घप्लुताः कथं विहिताः स्युः? यथा कथं वा विहिताः स्युः। स्वसंज्ञया वा अथवा अप्रधानभूताः वा यथा कथञ्चित् विहिताः, ते सर्वे किं भवन्ति? अचः स्थाने भवन्ति इति। एवं वा? अत्र विशेषणं किमपि नास्ति। ह्रस्वदीर्घप्लुताः अचः स्थाने भवन्ति इति ह्रस्वदीर्घप्लुतः इत्यस्य विशेषणं किमपि नास्ति। इत्युक्ते तत्र एवं विशिष्टाः ह्रस्वदीर्घप्लुताः इति किमपि नास्ति। यथा कथञ्चित् विहिताः इति अर्थः तस्य, सामान्येन विहिताः इति। इत्युक्ते ह्रस्वशब्दम् उच्चार्य वा विधानं कुर्वन्तु अथवा अ इति विधानं कुर्वन्तु, तत्र ह्रस्वधर्मः अन्तर्भूतः तिष्ठति, अप्रधानभूतः। अकारो भवति, अत्र ह्रस्वः अपि विधीयते, अप्रधानभूतः। क्वचित् ह्रस्व एव भवति, यथा अत्र पठितं किं ह्रस्वोनुपुंसके प्रातिपदिकस्य इत्यत्र ह्रस्व एव भवति इति पठितं।
ह्रस्वस्यैव विधानं, प्राधान्येन ह्रस्वस्य विधानं, क्वचित् अप्राधान्येन ह्रस्वस्य विधानम्, उभयम् अत्र परिगृहीतं भवति। ह्रस्वदीर्घप्लुताः अचः स्थाने भवन्ति इति अस्मिन् वाक्ये। इष्टं वा इदम्? वस्तुतः नेष्यते, एवं वा? यत्र ह्रस्वशब्दद्वारा ह्रस्वस्य विधानं भवति तत्रैव अचः इति परिभाषा उपतिष्ठेत इति इष्यते। नो चेत् यदादीनामः इति सूत्रमपि अकारस्य स्थाने अकारं विदध्यात्। अतः तृतीयमिदं वाक्यम्, अच् ह्रस्वदीर्घप्लुतः अचश्च इति। अच् ह्रस्वदीर्घप्लुतः अचश्च। इदानीम् अच् वर्णाः अचः स्थाने भवन्ति। कीदृशाः इति चेत् ह्रस्व इति विशिष्टाः अचः। ह्रस्व इति विशिष्टः अच् अचः स्थाने भवति। दीर्घः इति विशिष्टः अच् ह्रस्वस्य अचः स्थाने भवन्ति इति। एवं तत्र ह्रस्वदीर्घप्लुताः विशिष्टाः भवन्ति, एवं वा? अवगतं वा? आम महोदय। हाँ, केवल अच के स्थान में होंगे इसकी कोई लाभ नहीं है। ह्रस्वदीर्घ प्लुत ये अच के स्थान में होंगे, इतने कहने से तो अनिष्ट होने लगेंगे। तो क्या कर दिया, अच और ह्रस्वदीर्घ प्लुत ये दोनों को अनुवृत्त करा दिया यहाँ पर। ऐसे अच के स्थान में होंगे जो ह्रस्व दीर्घ प्लुत इससे विशिष्ट हो। मतलब अच का विधान ह्रस्व शब्द के उच्चारण से विधान हो जहां पर, तो ये स्वसंज्ञा विधानम। स्वसंज्ञा विधानम ये जो है ये कहां से प्राप्त हुआ हमें? अच पद के अनुवृत्ति से होगा। ह्रस्व दीर्घ प्लुत तो अनुवृत्त होंगे ही होंगे, हाँ, परंतु अच शब्द का भी अनुवृत्त करेंगे तो ये स्वसंज्ञा विधानम ये अर्थ आएगा। अब इको गुण वृद्धि और अचश्च इस दोनों परिभाषाओं में अंतर क्या है? इको गुण वृद्धि सूत्र में गुण और वृद्धि दोनों सूत्र में भी पठित हैं और साथ साथ वो दोनों शब्द अनुवृत्त भी हो रहे हैं। गुण शब्द से अनुवृत्तिरपि वर्तते, वृद्धि शब्द से अनुवृत्तिरपि वर्तते। एवं अनुवर्तमानं सत् पुनः सूत्रे गुणवृद्धि इति शब्दः पठ्यते। अतः गुणः इति यो गुणः, वृद्धिः इति या वृद्धिः, इत्युक्ते स्वसंज्ञया यत्र गुणस्य विधानं, स्वसंज्ञया यत्र वृद्धेः विधानं, तत्र इकः इति षष्ठ्यन्तं पदमुपतिष्ठते इति वक्तुं प्रभवामः वयम्। एवं वा? एवमेव अत्रापि ह्रस्वदीर्घप्लुतशब्दैः यत्र ह्रस्वदीर्घप्लुतविधानं भवति अथवा अज्विधानं भवति तत्र इदं सूत्रं गच्छति इति सूत्रार्थः अपेक्षितश्चेत् किं किम् अनुवर्तनीयम् इति चेत् अच् इति पदस्य अनुवृत्तिः स्यात्, ह्रस्वदीर्घप्लुतः इत्यस्यापि अनुवृत्तिः स्यात्। इत्युक्ते ह्रस्वदीर्घप्लुताः इत्येवं विशिष्टाः ये अच् अथवा ये अचः ते अचः स्थाने भवन्ति। ह्रस्वदीर्घप्लुतविशिष्टः यः अच् सः अचः स्थाने भवति इत्युच्यते। तदा ह्रस्वः इति अच् स्यात्। ह्रस्वः इति शब्दम् उच्चार्य यत्र अज् विधानं भवति, इत्युक्ते ह्रस्वो नपुंसके प्रातिपदिकस्य अकृत्सार्वधातुकयोर्दीर्घः वाक्यस्य टेः प्लुत उदात्तः इति अत्र ह्रस्व शब्दद्वारा अज् विधानं वर्तते, दीर्घशब्दद्वारा दीर्घविधानं वर्तते, प्लुतशब्दद्वारा प्लुतविधानं वर्तते। अत्र ह्रस्वदीर्घप्लुतविशिष्टाः अचः विधीयन्ते, तत्र इयं परिभाषा गच्छति। अवगतं वा? संज्ञया विधाने नियमः इति कथं लभ्यते इति चेत् अच् इति पदम् अनुवर्तते इति कारणेन। अत्र हेतुं वदति
स्वसंज्ञया विधाने नियमः इति वाक्यस्य कः हेतुः अथवा किं कारणम् इति चेत् अच् इति पदम् अनुवर्तते अतः। तेन इह मा भूत् किं न भवति द्यौः पन्थाः सः द्युभ्यां द्युभिः। अत्र द्यौः इत्यत्र कः आदेशः दिवशब्दस्य औकारादेशो भवति सौ परतः दिव औत्। इदानीम् औकारः विधीयते। अयम् औकारः यद्यपि दीर्घगुणयुक्तः औ इति द्विमात्राकालिकः परन्तु दीर्घ इति विशिष्टः नास्ति औकारः। दीर्घ इति शब्देन विशिष्टः नास्ति यद्यपि दीर्घ इति गुणः तस्मिन् अस्ति औकारे परन्तु दीर्घः अथवा औकारः विधीयमानः दीर्घः औ इति नोच्यते केवलः औ इति उच्यते सूत्रे दिव औत् इत्यत्र। एवं वा? अतः यत्र अज्विधानम् अस्ति परन्तु स्वसंज्ञया विधानं नास्ति अतः वकारस्यैव औकारादेशः द्यौः पन्थाः। अत्रापि पथिमत्तिर्भुक्षाम् आत् इति आकारः विधीयते परम् आकारः दीर्घसंज्ञाद्वारा न विधीयते केवलः साक्षात् विधीयते। सः इत्यत्र त्यदादीनाम् अह इति अकारः एकमात्राकालिकः विधीयते परं ह्रस्वः अकारः इति नोच्यते केवलः अकारः इत्येव उच्यते। एवं द्युभ्यां द्युभिः इत्यत्र दिव उत् इति उकारादेशः। अयमपि यद्यपि ह्रस्वसंज्ञकः अस्ति परं ह्रस्वः उकारः इति उच्चार्य न विहितः केवलः उ दिव उत् इति उकारः विहितः। अतः एतेषु स्थानेषु अयं नियमः न गच्छति। अत्र नियमः नास्ति। अचः एव स्थाने वेदितव्याः इति नियमः नास्ति। अवगतं वा? आम्, अधुना स्पष्टम्। आं महोदय। इदानीं स्मारयति न्यासकारः किमिति ननु च द्यौः इत्यादीनि त्रीणि उदाहरणानि द्यौः पन्थाः सः इत्यादि प्रत्युदाहरणानि यानि प्रदर्श्यन्ते तानि उदाहरणानि इको गुणवृद्धि इति सूत्रस्यापि एतानि प्रत्युदाहरणानि इत्युक्तम्। इको गुणवृद्धि इक एव स्थाने वेदितव्याः गुणवृद्धिशब्दाभ्यां यत्र गुणवृद्धिः विधीयेते तत्र इक एव स्थाने भवन्ति इति उक्तम्। एवं वा? इक इति षष्ठ्यन्तं पदम् उपतिष्ठते इत्युक्तं तत्र। इत्युक्ते दिव औत् इत्यत्र औकारः विधीयते। अयम् औकारः कस्य नाम औकारः वृद्धिसंज्ञकः अस्ति वा न वा? आम्। औकारः वृद्धिसंज्ञकः। औकारः यद्यपि वृद्धिसंज्ञकः परं दिव औत् इति उच्यते दिवो वृद्धिः इति नोच्यते। एवं वा? अतः इको गुणवृद्धिः इति परिभाषा न गच्छति। अतः दिव् इति इकारस्य स्थाने औकारादेशो न भवति इति इको गुणवृद्धिः इत्यत्र प्रत्युदाहरणरूपेण एतानि प्रत्युदाहरणानि प्रदर्शितानि द्यौः पन्थाः सः इति। तानि एव उदाहरणानि अत्रापि प्रत्युदाहरणरूपेण प्रदर्श्यन्ते। यदि एतानि शब्दानि एतानि पदानि अथवा एतानि उदाहरणानि इको गुणवृद्धि इति नियमादेव वारितानि भवन्ति किमर्थम् अत्र इदं सूत्रं किमर्थम् अपेक्षितम्? यदि एतद्वारणार्थम् अचश्च इति परिभाषा क्रियते तर्हि एतत्तु वारितं तेनैव इको गुणवृद्धि इत्यनेनैव। किमर्थम् अत्र क्रियते? ननु च द्यौः इत्यादीनि त्रीणि उदाहरणानि इको गुणवृद्धि इत्यनेन एव संज्ञाविधाननियमेन सिद्धानि। तत्र हि तस्यापि एतानि प्रत्युदाहरणानि प्रागुपन्यस्तानि। तस्मात् नार्थः एतदर्थेन द्यौः पन्थाः सः इति एतदर्थेन संज्ञया विधीयमाने नियमेन मास्तु। किमर्थं संज्ञाद्वारा विधानं कर्तव्यं? किमपि नास्तु। अच्पदस्य अनुवृत्तिर्मास्तु स्वसंज्ञया विधानं मास्तु इति चेत् न। एतानि उदाहरणानि सन्ति परं सत्यमेतत् एवं मन्यते द्युभ्यां द्युभिः इत्येवमर्थं संज्ञाविधाने नियमः कर्तव्यः। अत्र द्युभ्यां द्युभिः इत्यत्र उकारादेशः विधीयते। सूत्रं किं? दिव उत्
दिव उत् इति उकारादेशः क्रियते। अयं दिव उत् इति उकारादेशः वृद्धिसंज्ञकः अस्ति वा? नास्ति। गुणसंज्ञकः अस्ति वा? गुणसंज्ञकः नास्ति। अकार एकार ओकाराणां गुणसंज्ञा उकारस्य नास्ति। इदानीम् अयम् उकारः ह्रस्वसंज्ञकः, स कुत्र स्यात्? अचश्च इति सूत्रेण इति नियमेन किं स्यात्? दि इति इकारस्य स्थाने स्यात् उकारादेशः। अतः स्वसंज्ञया विधाने नियमः अत्रापि अपेक्षणीयः। नो चेत् दिव उत् इति सूत्रे अत्र उत् इति विधीयते, ह्रस्वः इति न विधीयते। ह्रस्वः इति विधीयते चेत् अचश्च इति परिभाषा गच्छति, नो चेत् न वकारस्य एव स्थाने लोन्त्यस्य इति नियमः अत्र इष्यते। सत्यमेतत् एवं मन्यते द्युभ्यां द्युभिः इत्येवमर्थं संज्ञाविधानेन यमः कर्तव्यः। नो चेत् न हि उकारस्य गुणसंज्ञा अस्ति नापि वृद्धिसंज्ञा अस्ति, यतः पूर्वेणैव संज्ञाविधाननियमादेव एतदपि सिद्ध्यते। इको गुणवृद्धि इति सूत्रेण इदं न सिद्ध्यति खलु द्युभ्यां द्युभिः। द्वौः पन्थाः सः इति एतानि उदाहरणानि सिद्ध्यन्ति, परन्तु द्युभ्यां द्युभिः इति पदद्वयं तावत् इको गुणवृद्धि इति सूत्रेण न सिद्ध्यति। अत्र तु तावत् उकारः इकारस्य स्थाने स्यात् यदि अच् इति पदं नानुवर्तते, स्वसंज्ञया विधाने नियमः इति नाङ्गीक्रियते, तर्हि अत्र अचश्च इति परिभाषा अत्रापि गच्छेत् द्युभ्यां द्युभिः इति। तस्मात् अन्यार्थोऽयं संज्ञाविधाननियमः द्युभ्यां द्युभिः इति एतदर्थं संज्ञाविधाने नियमः कृतः। सोऽयं क्रियमाणः येऽपि विस्मरणशीलाः छात्राः सन्ति तेषां कृते पूर्वस्य नियमस्य प्रयोजनं न स्मरन्ति, इको गुणवृद्धि इति सूत्रस्य स्वसंज्ञया विधाने किं प्रयोजनम् इति ये न स्मरन्ति तान् अनुगृहीतुं पुनः स्मारयति। द्वयोः पन्थाः सः इति एवमर्थोऽपि भवति। अवगतं वा? मुख्यं प्रत्युदाहरणं तावत् द्युभ्याम् अथवा द्युभिः इति। तेनैव सह द्वयोः पन्थाः सः इति एतानपि प्रत्युदाहरणरूपेण प्रदर्शनम्। अवगतं वा? एतेन अचश्च इति परिभाषासूत्रं परिसमाप्तम्। अस्तु।